नमस्काराः प्रणामाः स्वागतमस्ति भवतां सर्वेषां अस्मिन् स्नातकोत्तर पाठ्यक्रमे ज्योतिष गणित विषये। खलु वयम् अस्मिन् ज्योतिष गणित विषये अद्य पञ्चदशं पत्रं पठिष्यामः। एतत् पञ्चदशं पत्रं रेखागणितं त्रिकोणमितिः गोलीरेखागणितं च एतैः विषयैः संबंधितम् अस्ति। अत्र वयं सप्तमं पाठं पठिष्यामः। अस्मिन् सप्तमे पाठे रेखागणितस्य 35 प्रतिज्ञा, 36, 37, 38, 39, 40, 41, 42, 43 एतामिताः प्रतिज्ञाः कथिताः सन्ति। अर्थात् एतासां सर्वासां प्रतिज्ञानां वयं ज्ञानं प्राप्स्यामः। यथा वयं जानीमः एव यत् एतस्य अध्ययनेन को लाभः, किं च वयं प्राप्स्यामः, तदहम् इदानीं भवन्तं सम्यक्तया बोधयामि, वदामि, भवन्तध्यानेन शृण्वन्तु। भवन्तः जानन्ति एव यदि समानान्तररेखयोः मध्ये निर्मितानां चतुर्भुजानां ज्ञानं कथं भवेत्, तस्य परिज्ञानाय एषः पाठः अस्माकं कृते आवश्यकः वर्तते। एतत् पाठं पठित्वा वयं समानान्तररेखयोः मध्ये चतुर्भुजानां वैशिष्ट्यज्ञानं प्राप्स्यामः। एवमेव त्रिभुजतुल्यताज्ञाने अपि वयं तत्र सिद्धाः भविष्यामः। समत्रिभुज, विषमत्रिभुज, एतेषां समेषां त्रिभुजानामपि स्वरूपं कथं भवति, निर्माणं कथं भवति, प्रक्रिया का भवति, तत्सर्वमपि वयं सम्यक्तया ज्ञास्यामः। तत्र कर्ण आश्रित यच्चतुर्भुजमस्ति, यच्च त्रिभुजमस्ति, तयोः द्वयोः अपि ज्ञानं कथं भवितुम् अर्हति, कथं भवितुं शक्नोति, तस्यापि विषये वयं सम्यक्तया एतस्य पाठस्य अध्ययनं कृत्वा ज्ञानं प्राप्तुं शक्नुमः। इदानीमहं विषयस्य परिचयं श्रावयामि, वदामि, भवन्तः ध्यानेन शृण्वन्तु। ज्योतिषशास्त्रे खलु विविधाः विषयाः गणितीय अवलम्बिताः सन्ति, गणितीय विषयावलम्बिताः सन्ति। तत्र अस्माकं सिद्धान्तः एव गणितः इति पर्यायेन सर्वत्र प्रसिद्धः एव अस्ति। यथा अयं प्रसिद्धः श्लोकः तं विषयं सम्यक्तया उद्घोषयति। त्रुट्यादिप्रलयान्तकालकलना मानप्रभेदः क्रमात् चारश्च द्विषदां द्विधा च गणितं प्रश्नास्तथा सोत्तरा भूधिष्ठ ग्रह संस्थितेश्च कथनं यंत्रादि यत्रोच्यते सिद्धान्तस्य उदाहरदोत्र गणित स्कन्ध प्रबन्धे बुधैः। अस्मिन् श्लोके गणितस्य सिद्धान्तस्य महती चर्चा कृता वर्तते। तत्र वयं तस्मिन् विषये जानीमः एव, शृण्मः एव। तत्र गणितस्य बहुविधाः शाखाः अपि प्रचलिताः सन्ति। तत्र यथा बीजगणितम्, अंकगणितम्, रेखागणितम्, ज्यामिति इत्येतेषां विषयाणां प्रयोगः अनुदिनं सर्वत्र कार्ये वयं कुर्मः एव। एवमेव अस्माकं मध्ये अस्माकं ऋषितुल्याः सुधाकर द्विवेदी महोदयाः जाताः खलु 19वीं शताब्द्यां ते गुरवः, ते विद्वांसः, रेखागणितस्य बहवः सिद्धान्ताः, बहून् सिद्धान्तान्ते संकलिताः तैः सुधाकर द्विवेदी महोदयैः। तेषु सिद्धान्तेषु एव सर्वत्र अस्माकं ज्योतिषशास्त्रस्य, सिद्धान्तशास्त्रस्य चर्चा प्रयोगः च कृतो वर्तते। तेषामेव प्रयोगः अधुना सर्वत्र वयं ग्रन्थेषु पश्यामः एव। एवं नास्ति यत् एतेषां प्रयोगः पूर्वस्मिन् न भवति, भवतासीत्, सर्वदा भवति स्म। ज्ञानं तु खलु कालक्रमानुसारेण शनैः शनैः वर्धमानो भवति, तथैव एतेषाम् अपि प्रयोगः पूर्वस्मिन् भवति स्म। परन्तु एतेषां प्रयोगः इदानीं बृहत्तया बहुषु स्थानेषु द्रष्टुं शक्यते। इदानीं वयं बहुषु स्थानेषु एतेषां प्रयोगं द्रष्टुं शक्नुमः। यथा यदि वदामश्चेत् कि यदा ग्रहादीनां वयं साधनं कुर्मः, तस्य साधनकाले, साधनप्रक्रियावसरे एतेषां प्रयोगो भवति। तथैव अक्षक्षेत्रादीनां यदा निष्पत्ति कथयामश्चेत् तस्मिन् कालेपि रेखागणितस्य प्रयोगः भवति।
त्रिकोण मिति इत्यस्य यदा ज्ञानं प्राप्नुमः एवमेव अस्य रेखागणितस्य प्रयोगः त्रिकोण मिति इत्यस्य ज्ञाने अपि भवति तथैव त्रिप्रश्नाधिकारे ये विषयाः उक्ताः सन्ति तेषामपि ज्ञानाय अस्य प्रयोगः भवति तथैव यदा ग्रहणसाधनं भवति लम्बनसाधनं भवति तदापि रेखागणितस्य प्रयोगः भवति चन्द्रश्रृङ्गोन्नति इत्यस्य यदा वयं ज्ञानं प्राप्नुमः तत्रापि अस्य प्रयोगः दृश्यते तत्र रेखागणितस्य प्रथमे अध्याये रेखात्रिभुजयोः निष्पत्तयः कथिताः सन्ति तत्र समद्विबाहु स्वरूपः त्रिभुजनियमः विषमत्रिभुजनियमः कोणनियमः त्रिभुजे भुजकोटिकरणसम्बन्धादीनां च नियमः सर्वत्र सम्यक्तया कथिताः वर्तन्ते तथैव द्वितीये अध्याये तृतीये अध्याये च वृत्तादीनां सम्यक्तया परिचयः वर्तते चतुर्थे अध्याये तत्र त्रिभुजचतुर्भुजादीनां परिचयो कथितो वर्तते एवमेव यदि वयं पश्यामः चेत् तर्हि गणितीयपक्षाणां वैशिष्ट्यज्ञानं तु ज्योतिषे एव अनेन प्राप्तुं भवितुमर्हति इति वयं वक्तुं शक्नुमः यथा उक्तं च द्विविधगणितमुक्तं व्यक्तमव्यक्तयुक्तं तत्कामननिष्ठः शब्दशास्त्रे पठितः यदि भवति तदेदं ज्योतिषं भूरिभेदं प्रपठितुमधिकारी शून्यथा नामधारी एतत् एषः श्लोकः सर्वथा सिद्धः भवति एताभिः विविधाभिः प्रतिज्ञाभिः अस्य पाठस्य संरचना कृता अस्ति तत्र रेखागणिते प्रतिज्ञासिद्धये प्रतिज्ञानिर्वचनात् आरभ्य उपपत्तिपर्यन्तं प्रायशः पञ्चसोपानानां प्रयोगः कृतः अस्ति अभीष्टसिद्धये पूर्वप्रतिज्ञानामपि तत्र मध्ये मध्ये कथनं द्रष्टुं शक्नुवन्ति भवन्तः एवमेव सर्वत्र सर्वेषाम् अङ्कगणितीयपक्षाणामपि यथा कथञ्चिदपि यत्र कुत्रापि आवश्यकतानुसारेण प्रयोगः रेखागणिते द्रष्टुं शक्नुवन्ति तत्र पारिभाषिकशब्दाः के इदानीं तानहं वच्मि वप्रक्षेत्रं किं कथ्यते तस्मिन् मध्ये उक्तं च द्वयोः वृत्तयोः मध्ये यत् क्षेत्रं भवति तदेव वप्रक्षेत्रं भवति एवमेव एकान्तरकोणः इत्यस्य आशयः कः तर्हि उच्यते द्वयोः रेखयोः भिन्न एकगतकोणः तदेव एकान्तरकोणः कोणां व्यासः वृत्तकेन्द्रात् परिधिद्वयगता या रेखा भवति स एव व्यासेन इति कथ्यते कोणः कः द्वयोः रेखयोः सम्बन्धमात्रेण उत्पन्नः यः स्वरूपः तदेव कोणः इति अधिककोणः कः नवति अंशात्मकात् अशीति अधिकशत अंशात्मकपर्यन्तं ये कोणाः भवन्ति ते अधिककोणाः इति कथ्यन्ते अजात्यत्रिभुजं किं यत्र एकोऽपि कोणः समकोणः न भवति अर्थात् नवत्यंशात्मकः कोणः न भवति तत्र तस्य नाम अजात्यत्रिभुजम् इति कथ्यते ज्या कानां ज्या तर्हि उच्यते चापस्य एकप्रान्तात् अन्यप्रान्तगतकेन्द्ररेखो परि यः लम्बः कृतः भवति सा एव ज्या इति कथ्यते एवमेव रूपम् इत्यस्य आशयः एकम् इति पदेन अत्र स्वीकृतं वर्तते भो छात्राः यथा वयं पाठे श्रुतवन्तः अद्य वयम् अस्मिन् पाठे पञ्चत्रिंशी प्रतिज्ञा इत्यस्य अध्ययनं कुर्मः तर्हि इदानीं पञ्चत्रिंशी प्रतिज्ञा भवतां समक्षे उपस्थाप्यते तदहं वच्मि भवन्तः ध्यानेन शृण्वन्तु तस्य सामान्य उद्देश्यमस्ति समानान्तररेखाद्वयमध्ये एकस्मिन् आधारे यावन्ति समानान्तरचतुर्भुजानि भवन्ति तानि परस्परं समानानि भवेयुः तु विशेषेण कथितम् अस्ति ई उ आ च समानान्तररेखयोः मध्ये ई उ आधारे आ का उ ई का ई उ च समानान्तरचतुर्भुजद्वयं तत्र वर्तते तदा तत् परस्परं तुल्यं भवेत् इति अस्मिन् चित्रे भवन्तः पश्यन्तु अस्य उपपत्तिम् अहं पठामि आ ई उ का समानान्तरचतुर्भुजमस्ति तत्र ई का कर्णरेखा खण्डद्वयं करोति अतः त्रिभुजः ई अ क समः त्रिभुजः ई उ क यथा चतुस्त्रिंशी या प्रतिज्ञा अस्ति तत्र कथितम् अर्थात् आ ई उ का चतुर्भुजः समः द्विगुणितं त्रिभुजेन ई उ क एवमेव का ई उ च चतुर्भुजस्य का उ कर्णरेखा खण्डद्वयं करोति तेन त्रिभुजम् ई उ क समः त्रिभुज ऊ क च इति भविष्यति अतः
चतुर्भुज का ई ऊच समह द्विगुणितम त्रिभुज ई ऊ का इति समो भविष्यति। यदि एवं अस्ति तर्हि आ ई का उ समह द्वि त्रिभुज ई ऊ का समह चतुर्भुज का ई ऊच तदा चतुर्भुज आ ई ऊ का समह चतुर्भुज का ई ऊच इति भविष्यति। यदि आ का ग च रेखयोः एक बिंदौ योगो न भवत भवतः तदा क्षेत्रम कथम भवति इत्यपि भवन्तः ध्यानेन अत्र पश्यन्तु। अत्र आ का ई ऊ यतः ते आ ई ऊ का समानांतर चतुर्भुजस्य भुजौ तत्र चतुर्थींशी या प्रतिज्ञा अस्ति तत्र कथितमेव। एवं ग च समम ई ऊ अतः आ का समम ग च इति स्वतः सिद्धम्। एतयोः ग का रेखायाः योजनेन आ का समम आ का यदि योज्यते कागा तत् समम भविष्यति ग च यदि योज्यते कागा तत् एवमपि वक्तुं शक्यते तत् समो भविष्यति आगा तदपि समो भविष्यति क च। अथ त्रिभुज ई ऊ च त्रिभुज ऊ का च मध्ये कोणः ई ऊ गा समो भविष्यति ऊ का च इति नवविंशीया प्रतिज्ञा आसीत् तत्र वयं ज्ञातवन्तः। आगा समः क च तथा आ ई समः काई अतः त्रिभुज ई ऊ गा समः त्रिभुज ऊ का च। तत्र एवं चेत् आ ई ऊ च क्षेत्रात् ई ऊ ग आ ई ऊ च क्षेत्रात् ई आ ग त्रिभुज विशोध्यते तत्र विशोधनं क्रियते चेत् ग ई ऊ च समानांतर चतुर्भुजम् अवशिष्टं भवति। तथैव ऊ का च त्रिभुजं यदि तत्र विशोध्यते आ ई ऊ का चतुर्भुजम् अवशिष्टं भवति। एतदपि स्वतः सिद्धम्। अतः एते चतुर्भुजे मिथः परस्परं समतुल्ये सिद्धे स्तः चेत् कबिन्दुतः पूर्वमेव ग बिन्दुः भवेत् तदा क्षेत्रं कथं भविष्यति इत्यपि भवन्तः अत्र पश्यन्तु। अत्र यत् आका गाचा रेखाभ्यां ग का रेखाखण्डस्य शोधनात् आगा काचा रेखे अवशिष्टे इत्यपि स्वतः सिद्धम्। त्रिभुज गा आ ई त्रिभुज च का उ मध्ये आगा समः काचा एवमेव आ ई समः काऊ एतदपि चतुस्त्रिंशी या प्रतिज्ञा आसीत् तस्मिन् वयम् अधीतवन्तः। तथा कोणः चाका ऊ समः कोणः गा आ ई अतः त्रिभुज गा आ ई समः त्रिभुज चाका ऊ इत्यपि चतुर्थ्यां प्रतिज्ञां वयं ज्ञातवन्तः। अतः अत्र एवं चेत् आ ई ऊ च क्षेत्रात् चाका ऊ त्रिभुजं शोध्यते तदा आ ई ऊ का चतुर्भुजम् अवशिष्टं भवति। यदि ग आ ई त्रिभुजं विशोध्यते तदा ग ई ऊ च समानांतर चतुर्भुजम् एव अवशिष्यते। एतदपि स्वतः सिद्धम्। अतः चतुर्भुजद्वयम् एव तुल्यं परस्परं समानं सिद्धति। अत्र इदानीं वयं षट्त्रिंशी या प्रतिज्ञा अस्ति तां षट्त्रिंशीं प्रतिज्ञां वयं पठामः। तत्र सामान्येन कथितम् यावन्ति तुलाधाराणि समानांतर चतुर्भुजानि समानांतर रेखयोः मध्ये भवन्ति तानि परस्परां समानानि भवेयुः। विशेषेण कथितम् अस्ति आब ईप समानांतर रेखयोः मध्ये आ ई ऊ क ग च प ब समानांतर चतुर्भुजे वर्तेते तयोः क्रमेण ई ऊ च प आधारो तुल्यौ तदा आ ई ऊ क तथा च ग च प ब समानांतर चतुर्भुजे परस्परं तुल्ये स्याताम् एवं भवेत्। एतत् अत्र स्वरूपं निर्मितमस्ति। तत्र कल्प्यते ईगा ऊब रेखे विधे तर्हि उपपत्ति एवं भविष्यति ई ऊ समः पाच स्वीकृतमेव तर्हि चाप समः गाव इत्यपि पठितम्। अतः ई ऊ समः गाव इत्यपि स्वतः सिद्धम्। अनयोः समानान्तरत्वात् ईगा ई गा समः ऊब अतः गा ई ऊबा समानांतर चतुर्भुजं स्वतः सिद्धं भवति। एवमेव आबा ईबा समानांतर रेखयोः मध्ये चतुर्भुजः आ ई ऊ का समः चतुर्भुजं गा ई ऊबा इत्थं भविष्यति। तर्हि एवं सति अत्र चतुर्भुज गा ई ऊबा समः चतुर्भुज ग च प ब इति भविष्यति। अतः आबा ऊ का ग च प ब समानांतर चतुर्भुजे परस्परं समाने स्तः इत्यपि स्वतः सिद्धं भवति।
इदानीम् अग्रिमां प्रतिज्ञां पठामः, एषा खलु सप्तत्रिंशी प्रतिज्ञा। अत्रुच्यते एकस्मिन् आधारे यावन्ति त्रिभुजानि समानान्तररेखयोः मध्ये भवन्ति तानि समानानि भवेयुः। तर्हि तत्कथं, तस्य विशेष कथनं कथ्यते। इउ अक समानान्तररेखयोः मध्ये इउ आधारे आ इउ का इउ त्रिभुजे वर्तेते। तत्र इउ इउ इत्यस्मिन् आधारे आ इउ का इउ त्रिभुजे स्तः। एते तुल्ये स्याताम्, तत्कथमिति इदानीं वयं पश्यामः पठामश्च। अत्र कल्पते आका रेखायाम् उभयतः गाचा बिंदु यावत् वर्धयित्वा आ उ रेखायाः समानांतरा गाई रेखा तथा काई समानांतरा ऊचा चा उ एका रेखा कार्या, यथा एकत्रिंशी प्रतिज्ञा इत्यत्र वयं ज्ञातवन्तः। उपपत्ति अत्र उच्यते समानांतर चतुर्भुजौ गाई उवा एवमेव काई ऊचा स्तः। तत्र इमौ अपि चतुर्भुजौ ई उ ग च समानान्तररेखयोः मध्ये ई उ आधारे स्तः, अतः इमौ अपि समानौ स्तः। कर्णरेखया समानान्तरचतुर्भुजस्य तुल्यं खण्डद्वयं स्वयमेव जायते। इति रीत्या त्रिभुज आ ई उ गा ई उ का समानान्तरचतुर्भुजस्य अर्धम् अस्ति। एवमेव त्रिभुज का ई उ आ अपि चतुर्भुज का ई उ च चतुर्भुजस्य अर्धम् एव। यद्येवं चेत् चतुर्भुज गा ई उ आ समः चतुर्भुज का ई उ च इति जायते। अतः वक्तुं शक्यते कोणः त्रिभुजः आ ई उ समः त्रिभुज का ई उ इति सिद्धं भवति इति वयं सम्यक्तया ज्ञातवन्तः। इदानीम् अग्रिमां प्रतिज्ञां वयं पठिष्यामः, ज्ञास्यामः, अवगमिष्यामः। एषा खलु अष्टात्रिंशी प्रतिज्ञा अस्ति। तत्र उच्यते समानान्तररेखयोः मध्ये तुल्याधाराणि यावन्ति त्रिभुजानि भवन्ति तानि परस्परं तुल्यानि स्युः। अक ई च समानान्तररेखयोः मध्ये आ ई उ क ग च त्रिभुजौ स्तः। यदि ई उ ग च आधारौ तुल्यौ भवेतां तर्हि तौ अपि त्रिभुजौ सर्वदैव तुल्यौ भवेतां, समानौ भवेतां। तत्कथमिति उच्यते आकारेखायाम् उभयत्र प ब चिह्नपर्यन्तं वर्धयित्वा पचिह्नं ब चिह्नपर्यन्तं वर्धयित्वा आउ समानान्तरा ई प तथा ग का समानान्तरा च ब एका रेखा कार्या अस्ति। उपपत्ति अस्ति अस्य। अत्र चतुर्भुज पा ई उ अ पा ई उ अ तस्मिन् खलु चतुर्भुज क क ग च ब समानान्तर चतुर्भुजौ प ब ई च समानान्तर रेखयोः मध्ये तथैव आ ई उ ग च तुल्याधारयोः उपरि भवतः। एवं वयं पश्यामः तर्हि अतः अतः तौ अपि तुल्यौ भवेताम्। यथा षड् त्रिंशी या प्रतिज्ञा आसीत् तत्र उक्तमस्ति समानान्तरचतुर्भुजस्य कर्णरेखया तुल्यं खण्डद्वयं भवति इति न्यायेन आ ई उ त्रिभुजं प ई उ अ समानान्तरचतुर्भुजस्य अर्धमेव भवति। एवमेव क ग च त्रिभुजमपि क ग च व समानान्तर चतुर्भुजस्य अर्धं भवति। अतः वक्तुं शक्यते त्रिभुज आ ई उ समः त्रिभुज क ग च इति स्वतः सिद्धं भवति। इदानीम् एकोनचत्वारिंशी प्रतिज्ञा उपस्थाप्यते भवतां पुरतः। एकस्मिन् आधारस्य एकपार्श्वे स्थितानि परस्पराणि तुल्यानि त्रिभुजानि समानान्तररेखयोः अन्तर्गतानि भवन्ति। तत्कथम्? इयु आधारस्य एकपार्श्वे त्रिभुज आ इयु समः त्रिभुज का इयु तदा उभौ अपि त्रिभुजौ समानान्तररेखाद्वयान्तर्गतौ भवेताम्, यथा अस्मिन् स्वरूपे द्रष्टुं शक्नुवन्ति। अत्र उपपत्तिः अस्ति आकारेखा, अत्र आदौ एका आकारेखा विधेया, इयम् इयु समानान्तरा भवति। एवम् उच्यते चेत् आक इयु समानान्तरे न तदा इयु समानान्तरा आगारेखा विधेया, उग च एका रेखा कार्या। उपपत्ति अस्ति इयु आधाररेखायाम् आ इयु गा इयु त्रिभुजौ स्तः, तत्र आगा इयु समानान्तररेखयोः मध्ये वर्तेते अतः तौ अपि परस्परं तुल्यौ। परन्तु अत्र त्रिभुज आ ई उ समः त्रिभुज का ई उ प्रतिज्ञायाम् एव स्वीकृतमस्ति, अतः
त्रिभुज गायु समः त्रिभुज कायु इति जायते, परंतु लघु त्रिभुजस्य बृहत् त्रिभुजेन न कदापि साम्यं भवति, अतः एवं नैव भवितुं शक्नोति। कथ्यते च आगा रेखा इयु रेखायाः समानांतरा न स्यात्, एवं आकारेखां विहाय नान्या काचित् अपि रेखा इयु समानांतरा भवितुम् अर्हति, अतः इयु आकारेखे समानांतरे निष्पन्ने भवतः। इदानीं वयं चत्वारिंशी या प्रतिज्ञा अस्ति तस्य अध्ययनं करिष्यामः। तत्र उक्तम् एकस्याः रेखायाः एकस्मिन् पार्श्वे तुल्याधारे स्थितानि समत्रिभुजानि समानान्तररेखा द्वयं मध्यगतानि भवन्ति। विशेष कथनमस्ति ई च रेखायाः एक पार्श्वे त्रिभुज आ इयु समः त्रिभुज क ग च तथा च आधारौ इयु समः ग च तदा ते त्रिभुजे समानान्तररेखा द्वय मध्यगते स्याताम्। तत्कथम्? तत्र कल्पयन्तु आकार रेखा एका कार्य आका एका रेखा कार्या अस्ति, तत्र सा ई च समानान्तरा स्यात्। उपपत्तौ उक्तम् यदि आका रेखा ई च रेखायाः समानान्तरा समानान्तरे न मन्येते तदा ई च समानान्तरा आपा एका अन्या रेखा कर्तव्या, तत्र पाचा एका रेखा कार्या। इयु ग च समान आधारे ई च अप समानांतर रेखयोः मध्ये आ इयु प ग च अत्र द्वौ त्रिभुजौ स्तः, ते तुल्ये भवतः, परन्तु त्रिभुज आ इयु समः त्रिभुज क ग च प्रतिज्ञामतमस्ति, अतः त्रिभुज प ग च समः त्रिभुज क ग च स्वतः सिद्धं भवति। एतेन लघु त्रिभुजं बृहत् त्रिभुजेन समं भवति इति नियम विरुद्धम्, अतः आपारेखा न कदापि ई च समानांतर समानांतरा भवेत्। एवमेव आकारेखां विहाय न कापि अन्या रेखा ई च समानांतरा भवितुम् अर्हति, अतः आक ई च रेखयोः समानांतरं समानांतरत्वं परस्परं स्वतः सिद्धं भवति। इदानीम् अग्रिमां प्रतिज्ञां पठिष्यामः, एषा खलु एकचत्वारिंशी प्रतिज्ञा। अत्र उक्तमस्ति यदि एकं चतुर्भुजं त्रिभुजं च एकस्मिन्नेव आधारे समानान्तररेखाद्वय मध्ये भवेत् तदा चतुर्भुजं त्रिभुजतः द्विगुणं भवेत्। विशेषेण उक्तम् आ इ उ का समानान्तर चतुर्भुजं गा इ उ त्रिभुजं च इ उ आधारे इउ आगा समानांतर रेखयो मध्ये चास्ति, अतः तदा त्रिभुज आईउ का समः द्वि गुण्यते यदि त्रिभुज ग इउ इत्यनेन स्यात्। तर्हि उपपत्ति अस्ति आदौ वयम् आउ एकां रेखां रेखायाः निर्माणं करिष्यामः, तर्हि उपपत्तौ आगच्छति इउ आगा समानांतर रेखयो मध्ये इउ आधारे स्तः, तत्र त्रिभुज आईयु त्रिभुज गायु त्रिभुजे स्तः, अतः ते अपि परस्परं तुल्ये भवतः। कर्णरेखया समानांतर चतुर्भुजं अर्धं करोति इति न्यायेन आईउ का समानांतर चतुर्भुजं आईयु त्रिभुजात् द्विगुणितं कृतम्, अतः त्रिभुज आईयु समः त्रिभुज गायु यद्यपि चतुर्भुज आईउ का समः द्विगुण्यते यदि त्रिभुज गा इउ इत्यनेन तदा स्वयमेव सिद्धं भवति। इदानीं वयं द्विचत्वारिंशी या प्रतिज्ञा अस्ति तस्याः अध्ययनं करिष्यामः। अभीष्ट त्रिभुज समानं एकं समानांतर चतुर्भुजं कर्तव्यमस्ति। यदि एकस्य कोणस्य अभीष्ट कोणेन समः स्यात् तदा विशेषः अस्ति। अत्र आ इयु एकं त्रिभुजम् अस्ति, तत्र क कोणश्च निर्दिष्टः अस्ति। एकं तादृक् चतुर्भुजम् आवश्यकम् अस्ति, अभीष्टम् अस्ति, यच्च आ इयु त्रिभुजेन तुल्यं स्यात् तथा यस्य एक कोणः क कोणेन समानः स्यात् इति वयम् इदानीं साधितुं प्रयत्नं करिष्यामः। तदहं पाठयामि, वच्मि, ध्यानेन शृण्वन्तु। कल्पयन्तु इयु भुजस्य गबिन्दौ तुल्यं खण्डद्वयं कृत्वा आगा एका रेखा कार्या अस्ति, यथा तत्र दशम्या दशमीया प्रतिज्ञा अस्ति तस्मिन् उक्तम्।
पुनः गाऊरेखायाः ग चिह्ने ककोण तुल्यम् ऊ ग च कोणम् निर्माण कोणस्य निर्माणं करणीयमस्ति यथा द्वात्रिंशी या प्रतिज्ञा अस्ति तत्र उक्तम् ग उ समानांतर आचापरेखा तथा ग च समानांतर उपरेखा विधेया यथा एकत्रिंशी प्रतिज्ञा इत्यत्र कथितम् एवं कोणः त्रिभुजः आयु समः त्रिभुज च ग उप इति स्यादेव उपपत्तो एवं भविष्यति गा उ आपारेखे समानांतरे तथा ई गा समः गाउ तर्हि त्रिभुज गाइयु समः त्रिभुज आ गा उ इति अष्टत्रिंशी अष्टात्रिंशी या प्रतिज्ञा अस्ति तत्र वयं ज्ञातवन्तः अतएव आयु त्रिभुजम् आगाउ त्रिभुजात् द्विगुणमेव अत्र एकस्मिन्नेव गाउ आधारे ई उ आ प समानांतरेखयोः मध्ये च गा उ प समानांतर चतुर्भुजम् आ गा उ त्रिभुजम् च तिष्ठति अतः चतुर्भुज च गा उ प समम् द्विगुणितम् आ गा उ त्रिभुज इति भविष्यति यथा वयम् एकचत्वारिंशी प्रतिज्ञा इत्यत्र ज्ञातवन्तः अतः त्रिभुज आयु समः द्विगुणितम् त्रिभुज आगाउ तथा त्रिभुज चागा उप द्विगुणितम् गुण्यते चेत् द्विगुणित आगाउ अतः त्रिभुज आयु चतुर्भुज चागा उप तत्र समानांतर चतुर्भुजे कोणः उगा च समः कोणः क अतः चागा उप इत्यस्मिन् चतुर्भुजे सर्वत्र समानांतरं चतुर्भुजं तादृक् संपन्नं भवति यच्च आयु त्रिभुजेन समानं भवेत् तद् एककोणं च अभीष्टेन कोणेन अभीष्टेन का कोणेन सर्वथा तुल्यमेव इति निष्पन्नं भवति इदानीं वयं त्रिचत्वारिंशी प्रतिज्ञा इत्यत्र अध्ययनं करिष्यामः भो छात्राः समानान्तरचतुर्भुजे कर्णाश्रितं समानान्तरचतुर्भुजं विहाय अवशिष्टं समानान्तरचतुर्भुजद्वयं परस्परं समानं भवेत् इति अभीष्टम् अस्ति विशेषेण उक्तम् आ इ उ का समानांच समानान्तरचतुर्भुजस्य आ उ कर्णः तत्र ग घ प च कर्णाश्रितचतुर्भुजं विहाय अवशिष्टम् इम म क समानान्तरचतुर्भुजद्वयं परस्परं तुल्यं स्यात् इति विशेषेण कथितमस्ति इदानीं वयं यदा चित्रं पश्यामः ते चेत् उपपत्तौ एवं भवितुं शक्नोति यदि आऊकरणरेखया आ इ ऊ का समानान्तरचतुर्भुजम् अर्धं क्रियते अतः त्रिभुज आ इ ऊ समः त्रिभुज आ का ऊ यथा चतुस्त्रिंशी या प्रतिज्ञा अस्ति तत्र ज्ञातवन्तः वयम् एवमेव आमाकरणेन अ ग म व समानान्तरचतुर्भुजम् अर्धः क्रियते अतः त्रिभुज आ ग म आ व समं भविष्यति एवमेव त्रिभुज म प उ म च उ त्रिभुजयोः त्रिभुजेन साम्यत्वं प्रदर्शयति अतः अ ग म त्रिभुजः यदि योज्यते म प उ इति त्रिभुजेन तत्समं भविष्यति आ म त्रिभुज तथा च योज्यते योजने सति म च उ इति त्रिभुज पर्यन्तम् अतः त्रिभुज आ इ उ समः त्रिभुज आ का उ अतः चतुर्भुज ईम सममस्ति चतुर्भुज म क इति यथेष्टं निष्पन्नं भवत्येव इदानीं वयं यदि सारांशम् अवगच्छामः तदा ज्ञायते अस्य पाठस्य अध्ययनेन माध्यमेन वयं किं किं ज्ञातवन्तः उच्यते समानान्तररेखायां मध्ये यावन्ति खलु चतुर्भुजानि भवन्ति तानि खलु परस्परं तुल्यानि भवन्ति अवधेयमस्ति समानान्तररेखाणां मध्ये यावत्पर्यन्तं चतुर्भुज निर्मितं भवति तानि सर्वाण्यपि चतुर्भुजानि परस्परं समानानि भवन्ति एवमेव यावन्ति तुल्याधाराणि त्रिभुजानि अर्थात् एकस्मिन् तुल्ये आधारे यावन्ति त्रिभुजानि निर्मितानि भवन्ति तर्हि समानान्तररेखायामेव भवन्ति तानि परस्परम् अपि तुल्यानि भवन्ति कथ्यते च अग्रे समानान्तरचतुर्भुजे कर्णाश्रितं समानान्तरचतुर्भुजं विहाय अवशिष्टं समानान्तरचतुर्भुजद्वयं परस्परं समानं भवति इत्थं समानान्तरचतुर्भुजस्य
वैशिष्ट्यानि अस्मिन् अध्याये यथोक्तानि प्रतिपादितानि सोदाहरणानि प्रस्तुतानि सन्ति। समानांतर चतुर्भुजस्य विविधाः पक्षाः अत्र समालोचिताः प्रस्तुताः कथिताः वर्तन्ते। अस्य अध्ययनेन भवन्तः सम्यक्तया ज्ञानं प्राप्तुं शक्नुवन्ति। पुनः पुनः अभ्यासेन ज्ञानस्य गाढत्वम् आयाति इति स्मरणीयं भवति। धन्यवादाः, शुभकामनाः।